नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डम् अष्टषष्टितमः सर्गः। जटायुः संस्कारः। रामः सम्प्रेक्ष्य तं गृध्रं भुवि रौद्रेण पातितं सौमित्रिं मित्रसम्पन्नम् इदं वचनमब्रवीत्। ममायं नूनमर्देषु यतमानो विहङ्गमः राक्षसेन हतः संख्ये प्राणांस्त्यजिदुस्त्यजान् अतिखिन्न शरीरेऽस्मिन् प्राणो लक्ष्मण विद्यते तथा स्वरविहीनोऽयं विक्लवः समुदीक्षते। जटायो यदि शक्नोषि वाक्यं व्याहरितुं पुनः सीतामाख्याहि भद्रं ते वदमाख्याहि चात्मनः। किं निमित्तो हरत् सीतां रावणस्तस्य किं मया अपराधं तु यं दृष्ट्वा रावणेन हृता प्रिया। कथं तच्चन्द्रसङ्काशं मुखमासीन् मनोहरं सीतया कानि चोक्तानि तस्मिन् काले द्विजोत्तम। कथं वीर्य कथं रूपः किं कर्मा स च राक्षसः क्व चास्य भवनं तात ब्रूहि मे परिपृच्छतः। तमुद्वीक्ष्य स धर्मात्मा विलपन्तमनाथवन् वाचा विक्लवया रामं जटायुरिदमब्रवीत्। हृता सा राक्षसेन्द्रेण रावणेन दुरात्मना मायामास्ताय विपुलां वाददुर्दिनसङ्कुलां। परिश्रान्तस्य मे तात पक्षौ चित्वा स राक्षसः सीतामादाय वैदेहीं प्रयातो दक्षिणां दिशम्। उपरुद्यन्ति मे प्राणाः दृष्टिर्भ्रमति राघव पश्यामि वृक्षान् सौवर्णान् उशीरकृतमूर्धजान्। येन यातो मुहूर्तेन सीतामादाय रावणः विप्रनष्टं धनं क्षिप्रं तत्स्वामी प्रतिपद्यते। विन्दो नाम मुहूर्तोऽसौ स च काकुत्स्थनाबुदत् त्वत्प्रियां जानकीं हृत्वा रावणो राक्षसेश्वरः। जशवद्वडिशं गृह्य क्षिप्रमेव विनश्यति न च त्वया व्यथा कार्या जनकस्य सुतां प्रति। वैदेह्यारंस्यसे क्षिप्रं हत्वा तं राक्षसं रणे असम्मूढस्य गृत्रस्य रामं प्रत्यनुभाषतः। आस्याशुश्रावरुदिरं म्रियमाणस्य सामिषं पुत्रो विश्रवसः साक्षात् भ्राता वैश्रवणस्य च। इत्युक्त्वा दुर्लभान् प्राणान् मुमोच्च पदकेश्वरः ब्रूहि ब्रूहीति रामस्य ब्रुवाणस्य कृताञ्जलेः। त्यक्त्वा शरीरं कृद्रस्य जग्मुप्राणा विहायसं स निक्षिप्य शिरो भूमौ प्रसार्य चरणौ तदा विक्षिप्य च शरीरं स्वं पपातधरणीतले। तं कृद्रं प्रेक्ष्यतां राक्षं कदासुमचलोपमं रामः सुबहुभिर्दुःखैः दीनः सौमित्रिमब्रवीत्। बहूनि रक्षसां वासे वर्षाणि वसता सुखम् अनेन दण्डकारण्ये विशीर्णमिक पक्षिणा अनेकवार्षिको यस्तु चिरकालसमुत्थितः। सोऽयमद्य हतः शेते कालो हि दुरतिक्रमः पश्य लक्ष्मण कृद्रोऽयम् उपकारी हतश्च मे। सीतामभ्यवपन्नो वै रावणेन बलीयसा गृत्रराज्यं परित्यज्य पितृपैतामहं महन्। मम हेतोरयं प्राणान् मुमोच्च पदकेश्वरः। सर्वत्र खलु दृश्यन्ते साधवो धर्मचारिणः। शूरा शरण्या सौमित्रे तिर्यज्ञो निगतेष्वपि सीताहरणजं दुःखं न मे सौम्य तथा गतम्। यथा विनाशो कृद्रस्य मत्कृते च परन्तप राजा दशरथ श्रीमान्
यथा मम महायशाः पूजनीयच्च मान्यच्च तथायं पदकेश्वरः सौमित्रे हरकाष्ठानि निर्मतिष्यामि पावकं गृत्रराजं दिदक्षामि मत्कृते निधनं गदं नादं पदकलोकस्य चितामारोपयाम्यहम् इमं दक्ष्यामि सौमित्रे हतं रौद्रेण रक्षसा यागदिर्यज्ञशीलानाम् आहिदाग्ने च यागदिः अपरावर्तिनां याच भूमिप्रदायिनां मया त्वं समनुज्ञातः गच्छ लोकाननुत्तमान् गृत्रराजमहासत्त्व संस्कृतच्च मया व्रज एवमुक्त्वा चितां दीप्ताम् आरोप्य पदकेश्वरं तदाह रामो धर्मात्मा स्वबन्धुमिव दुःखितः रामोत सह सौमित्रिः वनं गत्वा स वीर्यवान् स्थूलान् हत्वा महारोहीन् अनुतस्तार तं द्विजम् रोहि मांसानि चोत्कृत्य पेशीकृत्य महायशाः शकुनाय ददौ रामः रम्ये हरितशाद्वले यत्तत्प्रेतस्य मर्त्यस्य कथयन्ति द्विजातयः तत्स्वर्गगमनं तस्य पित्र्यं रामो जजाबः ततो गोदावरीं गत्वा नदीं नरवरात्मजौ उदगं चक्रतुस्तस्मै गृत्रराजाय तावुपं शास्त्रदृष्टेन विधिना जलं कृद्राय राघवं स्नात्वा तौ गृत्रराजाय उदगं चक्रतुस्तदा सगृत्रराजः कृतवान् यशस्करं सुदुष्करं कर्मरणे निपातितः महर्षिकल्पेन च संस्कृतस्तथा जगाम पुण्यां गतिमात्मनः शुभां कृतोदगौ तावविपक्षि सत्तमे स्थिरां च बुद्धिं प्रणिधाय जग्मधुः प्रवेश्य सीताधिगमे ततो मनः वनं सुरेन्द्राविव विष्णुवासवं इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे जटायुस्संस्कारो नाम अष्टषष्टितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।